पंचमोऽध्यायः। शौनक उवाच। गोप्यो गोलोके किं नित्या किं नु कल्पिताः। मम सन्देहभेदार्थं तन्मे व्याख्यातुमर्हसि। सौतिरुवाच। सर्वाधिसृष्टोता कृप्ताः प्रलये स्थिताः। सर्वाधिसृष्टिकथनं यन्मया कथितं द्विज। सर्वाधिसृष्टो कृप्तो च नारायण महेश्वरो। प्रलये व्यक्तो स्थितो तो प्रकृतिश्च सा। सर्वादौ ब्रह्मकल्पस्य चरितं कथितं द्विज। वाराहपाद्मकल्पौ द्वौ कथयिष्यामि श्रोष्यसि। ब्राह्मवाराहपाद्माश्च कल्पाश्च त्रिविधा मुने। यथा युगानि चत्वारि क्रमेण कथितानि च। सत्यं त्रेता द्वापरं च कलिश्चेति चतुर्युगम्। त्रिशतैश्च षष्ट्यधिकैर्युगैर्दिव्यं युगं स्मृतम्। त्रिशतैश्च षष्ट्यधिकैर्युगैर्दिव्यं युगं स्मृतम्। मन्वन्तरं तु दिव्यानां युगानामेकसप्ततिः। चतुर्दशेषु मनुषु गतेषु ब्रह्मणो दिनम्। त्रिशतैश्च षष्ट्यधिकैर्दिनैर्वर्षं च ब्रह्मणः। अष्टोत्तरं वर्षशतं विधेरायोर्निरूपितम्। एतन्निमेषकालस्तु कृष्णस्य परमात्मनः। ब्रह्मणश्चायुषा कल्पः कालविद्भिर्निरूपितः। क्षुद्रकल्पा बहुतरास्ते संवर्तादय स्मृताः। सप्तकल्पान्तजीवीस मार्कण्डेयश्च तन्मतः। ब्रह्मणश्च दिनेनैव सकल्पपरिकीर्तितः। विधेश्च सप्तदिवसे मुनेरायोर्निरूपितम्। ब्राह्मवाराहपाद्माश्च त्रयकल्पा निरूपिताः। कल्पत्रये यथा सृष्टिः कथयामि निशामय। ब्राह्मे च मेदिनीं सृष्ट्वा स्रष्टा सृष्टिं चकारसः। मधुकैटभयोश्चैव मेधसा चाज्ञया प्रभोः। वाराहेतां समुद्धृत्य लुप्तां मग्नां रसतलात्। विष्णोर्वराहरूपस्य द्वारा चातिप्रयत्नतः। पाद्मे विष्णोर्नाभिपद्मे स्रष्टा सृष्टिं विनिर्ममे। त्रिलोकीं ब्रह्मलोकान्तां नित्यलोकत्रयं विना। एतत्तु कालसंख्यानम् उक्तं सृष्टिनिरूपणे।
किञ्चिन्निरूपणं सृष्टे किं भूय श्रोतुमिच्छसि? शौनक उवाच अतः परं किं चकार भगवान् सात्वतं पतिः एतान् सृष्ट्वा किं चकार तन्मे व्याख्यातुमर्हसि? सौतिरुवाच अतः परं तु गोलोकेशो महान् प्रभुः एतान् सृष्ट्वा जगामासो सुरम्यं रासमण्डलम् एतैः समेतैर्भगवान् अतीव कमनीयकम् रम्याणां कल्पवृक्षाणां मध्येतीव मनोहरम् सुविस्तीर्णं च सुसमं सुस्निग्धं मण्डलीकृतम् चन्दना गुरुकस्तूरी कुङ्कुमैश्च सुसंस्कृतम् दधिलाजसक्तुधान्यदूर्वापर्णपरिप्लुतम् पट्टसूत्रग्रन्थियुक्तं नवचन्दनपल्लवैः संयुक्तरम्भास्तम्भानां समूहै परिवेष्टितम् सद्रत्नसारनिर्माण मण्डपानां त्रिकोटिभिः रत्नप्रदीपज्वलितैः पुष्पधूपादिवासितैः शृङ्गारार्हभोगवस्तु समूह परिवेष्टितम् अतीव ललिताकल्पतल्पयुक्तैः सुशोभितम् तत्र गत्वा च तैः सार्धं समुवास जगत्पतिः दृष्ट्वा रासं विस्मितास्ते बभूवुर्मुनिसत्तमा आविर्बभूव कन्यैका कृष्णस्य वामपार्श्वतः धावित्वा पुष्पमाणीय दधावर्घ्यं प्रभोपदे रासे सम्भूय गोलोके सा दधाव हरे पुरः तेन राधा समाख्याता पुरा विद्भिर्द्विजोत्तमा प्राणाधिष्ठातृदेवी सा कृष्णस्य परमात्मनः आविर्बभूव प्राणेभ्यः प्राणेभ्योऽपि गरीयसी देवी षोडशवर्षीया नवयौवनसंयुता वह्नि शुद्धां शुकाधाना सस्मिता सुमनोहरा सुकोमलाङ्गी ललिता सुन्दरीषु च सुन्दरी बृहन्नितम्बभारार्था पीनश्रोणिपयोधरा बन्धुजीवजिता रक्तसुन्दरोष्टाधरावरा मुक्ता पङ्क्तिजिता चारु दन्तपङ्क्तिर्मनोहरा शरत्पार्वणकोटीन्दु शोभामृष्टशुभानना चारु सीमन्तिनी चारु शरत्पङ्कजलोचना खगेन्द्रचञ्चुविजिता चारुनासा मनोहरा स्वर्णगण्डूकविजिते
गण्डयुग्मे च बिभ्रति दधते चारुकर्णे च रत्नाभरणभूषिते चन्दना गुरुकस्तूरी युक्तकुङ्कुमबिन्दुभिः सिन्दूरबिन्दुसंयुक्त सुकपोला मनोहरा सुसंस्कृतं केशपाशं मालते माल्यभूषितम् सुगन्धकभरिभारं सुन्दरं दधति सती स्थलपद्मप्रभामुष्टं पादयुग्मं च बिभ्रति गमनं कुर्वती सा च हंसकञ्जनगञ्जनं सद्रत्नसारनिर्माणां वनमाली मनोहरां हारं हीरकनिर्माणं रत्नकेयूरकङ्कणं सद्रत्नसारनिर्माणं पाशकं सुमनोहरम् अमूल्यरत्ननिर्माणं वनन्मञ्जीररञ्जितम् नानाप्रकारचित्राढ्यं सुन्दरं परिबिभ्रति सा च सम्भाष्य गोविन्दं रत्नसिंहासने वरे उवास सस्मितभर्तुः पश्यन्ते मुखपङ्कजम् तस्याश्च लोमकूपेभ्यः सद्यो गोपाङ्गनागणः आविर्बभूव रूपेण वेशेनैव च तत्समः लक्षकोटिपरिमितः शश्वत्सुस्थिरयौवनः संख्याविद्भिश्च संख्यातो गोलोके गोपिकागणः कृष्णस्य लोमकूपेभ्यः सद्यो गोपगणो मुने आविर्बभूव रूपेण वेशेनैव च तत्समः 30 कोटिपरिमितः कमनीयो मनोहरः संख्याविद्भिश्च संख्यातो भल्लवानां घनश्रुतौ कृष्णस्य लोमकूपेभ्यः सद्यश्चाविर्बभूवः नानावर्णो भोगणश्च शश्वत्सुस्थिरयौवनः बलिवर्धासुरभ्यश्च वत्सा नानाविधाशुभाः अतीव ललिता श्यामा बह्व्यो वै कामधेनवः तेषामेकं बलिवर्धं कोटिसिंहसमं बले शिवाय प्रददौ कृष्णो वाहनाय मनोहरम् कृष्णाङ्ग्रे नखरन्ध्रेभ्यो हंसपङ्कितर्मनोहरा कृष्णाङ्ग्रे नखरन्ध्रेभ्यो हंसपङ्क्तिर्मनोहरा आविर्बभूव सहसा स्त्रीपुंवत्ससमन्विता तेषामेकं राजहंसं महाबलपराक्रमं वाहनाय ददौ कृष्णो ब्रह्मणे च तपस्विने वामकर्णस्य विवरात् कृष्णस्य परमात्मनः गणश्वेततुरङ्गाणाम् आविर्भूतो मनोहरः
तेषामेकं च श्वेताश्वं धर्मार्थं वाहनाय च ददौ गोपाङ्गनेशश्च सम्प्रीत्यासुरसंसदि दक्षकर्णस्य विवरात् पुंसश्च सुरसंसदि आविर्भूता सिंहपङ्क्ते महाबलपराक्रमा तेषामेकं ददौ कृष्णः प्रकृत्यै परमादरम् अमूल्यरत्नमाल्यं च वरं यदभिवाञ्छितम् कृष्णो योगेन योगीन्द्रश्चकार रथ पञ्चकम् शुद्धरत्नेन्द्र निर्माणं मनोयायी मनोहरम् लक्षयोजनमूर्ध्वे च प्रस्थे च शतयोजनम् लक्षचक्रं वायुरहं लक्षक्रीडागृहान्वितम् शृङ्गारार्हं भोगवस्तु तल्पासङ्ख्यः समन्वितम् रत्नप्रदीपलक्षाणां वाजिभिश्च विराजितम् नानाचित्रविचित्राढ्यम् सद्रत्नकलशोज्ज्वलम् रत्नदर्पणभूषाढ्यं शोभितं श्वेतचामरैः वह्निशुद्धां शुकैश्चित्रैर्मुक्ताजालैर्विभूषितम् मणीन्द्रमुक्तामाणिक्य हीरहार विराजितम् आरक्तवर्णरत्नेन्द्र सारनिर्माण कृत्रिमैः पङ्कजानाम सङ्ख्यैश्च सुन्दरैश्च सुशोभितम् ददौ नारायणायैकं तेषां मध्ये द्विजोत्तमः एकं दत्त्वा राधिकायै ररक्षा शेषमात्मने एकं दत्त्वा राधिकायै ररक्षा शेषमात्मने आविर्बभूव कृष्णस्य गुह्यदेशात् ततः परं पिङ्गलश्च पुमानेकः पिङ्गलैश्च गणैः सह आविर्भूता यतो गुह्यात् तेन ते गुह्यका स्मृताः यः पुमांस कुबेरश्च धनेशो गुह्यकेश्वरः बभूव कन्यका चैका कुबेरे वाम पार्श्वतः कुबेरपत्नी सा देवी सुन्दरेण मनोरमा भूतप्रेतपिशाचाश्च कूष्माण्ड ब्रह्मराक्षसाः वेताला विकृतास्तस्या विर्भूता गुह्यदेशतः शङ्खचक्र गदापद्मधारिणो वनमालिनः पीतवस्त्रपरिधानाः सर्वे श्यामचतुर्भुजाः किरीटिन कुण्डलिनो रत्नभूषणभूषिताः आविर्भूता पार्षदाश्च कृष्णस्य मुखतो मुने चतुर्भुजान् पार्षदांश्च ददौ नारायणाय च गुह्यकान् गुह्यकेशाय भूताधीञ्चङ्कराय च द्विभुजा श्यामवर्णाश्च जपमालाकरवराः ध्यायन्तश्चरणाम्भोजं
कृष्णस्य सततं मुदा दास्यो नियुक्ता दशाश्चै वार्ग्यमादाय यत्नतः आविर्भूता वैष्णवाश्च सर्वे कृष्णपरायणाः पुलकाङ्कित सर्वाङ्गाः साश्रुनेत्रा सगद्गदा आविर्भूता पादपद्मात् पादपद्मैकमानसाः आविर्बभूव कृष्णस्य दक्षनेत्राद्भयङ्कराः त्रिशूलपट्टिशधरास्त्रिनेत्राश्चन्द्रशेखराः दिगम्बरा महाकाय ज्वलदग्निशिखोपमाः ते भैरवा महाभागाः शिवतुल्याश्च तेजसा रुरुसंहारकालाख्या असितक्रोधभीषणाः महाभैरव कट्वाङ्गा वित्यष्टौ भैरवा स्मृताः आविर्बभूव कृष्णस्य वामनेत्राद्भयङ्करः त्रिशूलपट्टिशव्याघ्रश्चर्माम्बरगदाधरः दिगम्बरो महाकायस्त्रिनेत्रश्चन्द्रशेखरः स ईशानो महाभागो दिक्पालानामधीश्वरः डाकिन्यश्चैव योगिन्यः क्षेत्रपाला सहस्रशः आविर्बभूवो कृष्णस्य नासिका विवरोदरात् सुरास्त्रिकोटि संख्याता दिव्यमूर्तिधरावराः आविर्बभूवो सहसा पुंसो वैपृष्टदेशतः इति श्रीब्रह्मवैवर्ते महापुराणे सौति शौनकसंवादे सृष्टिनिरूपणे ब्रह्मखण्डे 5मोऽध्यायः।